श्रीगणेशाय नमः। श्रीसाम्ब सदाशिवाय नमः। श्रीविश्वनाथस्तोत्रम्। ॐ श्रीराजराजेश्वर विश्वनाथ हे धूर्जटे निर्गुणचन्द्रमौले प्रियोऽसि मे हे मृगराजचर्मन् मां पाहि नित्यं भुजगेन्द्रमालिन्। श्रीराजराजेश्वर विश्वनाथ त्रिनेत्रधारिन् गिरिजेश शम्भो प्रकाशितानाथ समस्तवेदाः देवास्त्रयश्चापि कृतास्त्वयैव। श्रीराजराजेश्वर विश्वनाथ त्वं रक्तवर्णः शिवसृष्टिकाले त्वं पोषणे शङ्करशुक्लवर्णः सृष्टयत्यये त्वं भवतीह कृष्णः कालत्रये त्वं समतां प्रपन्नः विकारलेशत्वयि नो कदाचित् त्वं शून्यचेष्टो हरशून्यकर्मा महानपि त्वं शिवशून्यरूपः। श्रीराजराजेश्वर विश्वनाथ त्वं ब्रह्मखं सर्वजनान्तरात्मा मायाविहीनः सिननामधारी सर्वैर्विहीनोऽपि च सर्वयुक्तः श्मशानवासिन् निजतारकाख्य मन्त्रेण पापौघजनं पुनासि देहावसाने भवता यथाहं श्रीराजराजेश्वर तारणीयः। दृष्टा पुरारे जनकर्मणस्त्वं दृष्ट्वा च तं नाथ विधाय शुद्धं तेजस्वरूपं निजरूपमेव करोसि हे विश्वजनाघिवास। श्रीराजराजेश्वर देहि बुद्धिं देहस्य सम्मोहि प्रकाशकस्त्वम् अन्तः शयानो भगवञ्जनानां जानासि शम्भो सकलं चरित्रम्। श्रीराजराजेश्वर विश्वनाथ पदाब्जयो मध्यगतो वसामि आराधयन् वामिह लोकनाथ देहि प्रभो मे द्विजवंशभक्तिं त्वदीय गेहे श्रुतयो द्विजाश्च सर्वे लभन्ते सततं च शान्तिं सदानुकूला हि तथैव दृष्टिः देया त्वया मेऽपि च विश्वनाथः जीवामि हे नाथ तवार्थमेव म्रिये च हे नाथ तवार्थमेव पुनर्भविष्यामि तवार्थमेव प्रदेहि शम्भो वरमेतमेव। अशेष शेषोऽपि च शेषशेष शेषाधिसायि प्रलये च शेषः श्रीराजराजेश्वर विश्वनाथ त्वं वर्णनातीत विचित्ररूपः देहावसाने मणिकर्णिकायाः तीरं त्वया नेयमिदं शरीरं श्रीराजराजेश्वर मे गतिस्त्वं न रक्षकः कोऽपि परस्त्वदन्यः। श्रीराजराजेश्वर विश्वनाथ समर्पयेऽहं भवदङ्घ्रिमूले शरीरमात्मानमशेषमेतत् सर्वं त्वदीयं शिव तुभ्यमेव। शिवो गतिर्मेऽस्ति शिवो मतिर्मे शिवोऽस्ति चित्तं शिव एव वित्तं शिवोऽस्ति बन्धुः शिवमेव मित्रं शिवात् परं किञ्चिदहं न जाने। शुभां मतिं मे प्रभवन् प्रदेहि हे राजराजेश्वर राजहंस राजाधिराजोऽपि च राजरूपः त्वमेव शम्भो सुमतिप्रदाता कष्टातिकष्टं हर मे पुरारे न गन्तुमिच्छाम्युदरं जनन्याः नायातुमिच्छामि पुनर्भवाब्धि त्वदीयरूपं मयि नित्यमस्तु। अहोति पुण्यं स्तव राजराजं
श्रीराजराजेश्वरनामयुक्तम् शृण्वन्ति गायन्ति च ये मनुष्यास्ते यान्ति पूताः परमेश्वरस्त्वम् पुण्यप्रदं स्तोत्रमिदं प्रभाते सायं पठेद्वा दिवसस्य मध्ये यदा कदा वा शिवसन्निधाने स सर्वसिद्धिं लभते मनुष्यः। श्रीराजराजेश्वर विश्वनाथ स्तोत्रं कृतं श्रीधरणीधरेण सिद्धोपसंगेन पुरारिपुर्या तत्प्रेरितेनात्ममनस्सुखार्थम् वित्तार्थी लभते वित्तम् सुतार्थी लभते सुतम् ज्ञानार्थी लभते ज्ञानम् सुखार्थी लभते सुखम्। ॐ श्रीराजराजेश्वर विश्वनाथ हे धूर्जटे निर्गुणचन्द्रमौले प्रियोऽसि मे हे मृगराजचर्मन् मां पाहि नित्यं भुजगेन्द्रमालिन्। श्रीराजराजेश्वर विश्वनाथ त्रिनेत्रधारिन् गिरिजेश शम्भो प्रकाशितानाथ समस्तवेदाः देवास्त्रयश्चापि कृतास्त्वयैव। श्रीराजराजेश्वर विश्वनाथ त्वं रक्तवर्णः शिवसृष्टिकाले त्वं पोषणे शङ्करशुक्लवर्णः सुष्टयत्यये त्वं भवतीह कृष्णः कालत्रये त्वं समतां प्रपन्नः विकारलेशत्वयि नो कदाचित् त्वं शून्यचेष्टो हरशून्यकर्मा महानपि त्वं शिवशून्यरूपः। श्रीराजराजेश्वर विश्वनाथ त्वं ब्रह्मखं सर्वजनान्तरात्मा मायाविहीनः सिननामधारी सर्वैर्विहीनोऽपि च सर्वयुक्तः श्मशानवासिन्निजतारकाख्य मन्त्रेण पापौघजनं पुनासि देहावसाने भवता यथाहम्। श्रीराजराजेश्वर तारणीयः दृष्टा पुरारे जनकर्मणस्त्वं दृष्ट्वा च तं नाथ विधाय शुद्धम् तेजस्वरूपं निजरूपमेव करोसि हे विश्वजनाघिवास। श्रीराजराजेश्वर देहि बुद्धिं देहस्य सम्बोहि प्रकाशकस्त्वम् अन्तः शयानो भगवञ्जनानां जानासि शम्भो सकलं चरित्रम्। श्रीराजराजेश्वर विश्वनाथ पदाब्जयो मध्यगतो वसामि आराधयन् वामिह लोकनाथ देहि प्रभो मे द्विजवंशभक्तिं त्वदीय गेहे श्रुतयो द्विजाश्च सर्वे लभन्ते सततं च शान्तिम् सदानुकूला हि तथैव दृष्टिः देया त्वया मेऽपि च विश्वनाथः जीवामि हे नाथ तवार्थमेव म्रिये च हे नाथ तवार्थमेव पुनर्भविष्यामि तवार्थमेव प्रदेहि शम्भो वरमेतमेव अशेषशेषोऽपि च शेषशेष शेषाधिसायि प्रलये च शेषः श्रीराजराजेश्वर विश्वनाथ त्वं वर्णनातीत विचित्ररूपः देहावसाने मणिकर्णिकायाः तीरं त्वया नेयमिदं शरीरम् श्रीराजराजेश्वर मे गतिस्त्वं न रक्षकः कोऽपि परस्त्वदन्यः श्रीराजराजेश्वर विश्वनाथ समर्पयेऽहं भवदङ्घ्रिमूले शरीरमात्मानमशेषमेतत् सर्वं त्वदीयं शिव तोभ्यमेव शिवो गतिर्मेऽस्ति शिवो मतिर्मे शिवोऽस्ति चित्तं शिव एव वित्तम् शिवोऽस्ति बन्धुः शिवमेव मित्रम्
शिवात् परं किञ्चिदहं न जाने शुभां मतिं मे प्रभवन् प्रदेहि हे राजराजेश्वर राजहंस राजाधिराजोऽपि च राजरूपः त्वमेव शम्भो सुमतिप्रदाता कष्टातिकष्टं हर मे पुरारे न गन्तुमिच्छाम्युदरं जनन्याः नायातुमिच्छामि पुनर्भवाब्धि त्वदीयरूपं मयि नित्यमस्तु अहोति पुण्यं स्तव राजराजम् श्रीराजराजेश्वर नामयुक्तम् शृण्वन्ति गायन्ति च ये मनुष्यास्ते यान्ति पूताः परमेश्वरस्त्वम् पुण्यप्रदं स्तोत्रमिदं प्रभाते सायं पठेद्वा दिवसस्य मध्ये यदा कदा वा शिवसन्निधाने स सर्वसिद्धिं लभते मनुष्यः श्रीराजराजेश्वर विश्वनाथ स्तोत्रं कृतं श्रीधरणीधरेण सिद्धोपसङ्गेन पुरारिपुर्या तत्प्रेरितेनात्मनःसुखार्थं वित्तार्थी लभते वित्तं सुतार्थी लभते सुतं ज्ञानार्थी लभते ज्ञानं सुखार्थी लभते सुखम् ॐ श्रीराजराजेश्वर विश्वनाथ हे धूर्जटे निर्गुणचन्द्रमौले प्रियोऽसि मे हे मृगराजचर्मन् मां पाहि नित्यं भुजगेन्द्रमालिन् श्रीराजराजेश्वर विश्वनाथ त्रिनेत्रधारिन् गिरिजेश शम्भो प्रकाशितानाथ समस्तवेदाः देवास्त्रयश्चापि कृताः स्वयैव श्रीराजराजेश्वर विश्वनाथ त्वं रक्तवर्णः शिवसृष्टिकाले त्वं पोषणे शङ्करशुक्लवर्णः सृष्टयत्यये त्वं भवतीह कृष्णः कालत्रये त्वं समतां प्रपन्नः विकारलेशत्वयि नो कदाचित् त्वं शून्यचेष्टो हरशून्यकर्मा महानपि त्वं शिवशून्यरूपः श्रीराजराजेश्वर विश्वनाथ त्वं ब्रह्मखं सर्वजनान्तरात्मा मायाविहीनः सिननामधारी सर्वैर्विहीनोऽपि च सर्वयुक्तः श्मशानवासिन् निजतारकाख्य मन्त्रेण पापौघजनं पुनासि देहावसाने भवता यथाहं श्रीराजराजेश्वर तारणीयः दृष्टा पुरारे जनकर्मणस्त्वं दृष्ट्वा च तं नाथ विधाय शुद्धं तेजस्वरूपं निजरूपमेव करोसि हे विश्वजनाघिवास श्रीराजराजेश्वर देहि बुद्धिं देहस्य सम्बोहि प्रकाशकस्त्वम् अन्तः शयानो भगवञ्जनानां जानासि शम्भो सकलं चरित्रम् श्रीराजराजेश्वर विश्वनाथ पदाब्जयो मध्यगतो वसामि आराधयन्वामिह लोकनाथ देहि प्रभो मे द्विजवंशभक्तिं त्वदीय गेहे श्रुतयो द्विजाश्च सर्वे लभन्ते सततं च शान्तिम् सदानुकूला हि तथैव दृष्टिः देया त्वया मेऽपि च विश्वनाथः जीवामि हे नाथ तवार्थमेव म्रिये च हे नाथ तवार्थमेव पुनर्भविष्यामि तवार्थमेव प्रदेहि शम्भो वरमेतमेव अशेषशेषोऽपि च शेषशेष शेषाधिसायि प्रलये च शेषः श्रीराजराजेश्वर विश्वनाथ त्वं वर्णनातीत विचित्ररूपः देहावसाने मणिकर्णिकायाः
तीरं त्वया नेयमिदं शरीरं श्रीराजराजेश्वर मे गतिस्त्वं न रक्षकः कोऽपि परस्त्वदन्यः श्रीराजराजेश्वर विश्वनाथ समर्पयेऽहं भवदङ्घ्रिमूले शरीरमात्मानमसे समेतत् सर्वं त्वदीयं शिव तोभ्यमेव शिवो गतिर्मेऽस्ति शिवो मतिर्मे शिवोऽस्ति चित्तं शिव एव वित्तं शिवोऽस्ति बन्धुः शिवमेव मित्रं शिवात् परं किञ्चिदहं न जाने शुभां मतिं मे प्रभवन् प्रदेहि हे राजराजेश्वर राजहंस राजाधिराजोऽपि च राजरूपः त्वमेव शम्भो सुमतिप्रदाता कष्टातिकष्टं हर मे पुरारे न गन्तुमिच्छाम्युदरं जनन्याः नायातुमिच्छामि पुनर्भवाब्धि त्वदीयरूपं मयि नित्यमस्तु अहोति पुण्यं स्तव राजराजं श्रीराजराजेश्वर नामयुक्तं शृण्वन्ति गायन्ति च ये मनुष्यास्ते यान्ति पूताः परमेश्वरस्त्वं पुण्यप्रदं स्तोत्रमिदं प्रभाते सायं पठेद्वा दिवसस्य मध्ये यदा कदा वा शिवसन्निधाने स सर्वसिद्धिं लभते मनुष्यः श्रीराजराजेश्वर विश्वनाथ स्तोत्रं कृतं श्रीधरणीधरेण सिद्धोपसङ्गेन पुरारिपुर्या तत्प्रेरितेनात्ममनःसुखार्थं वित्तार्थी लभते वित्तं सुतार्थी लभते सुतं ज्ञानार्थी लभते ज्ञानं सुखार्थी लभते सुखम् ॐ श्रीराजराजेश्वर विश्वनाथ हे धूर्जटे निर्गुणचन्द्रमौले प्रियोऽसि मे हे मृगराजचर्मन् मां पाहि नित्यं भुजगेन्द्रमालिन् श्रीराजराजेश्वर विश्वनाथ त्रिनेत्रधारिन् गिरिजेश शम्भो प्रकाशितानाथ समस्तवेदाः देवास्त्रयश्चापि कृताः स्वयैव श्रीराजराजेश्वर विश्वनाथ त्वं रक्तवर्णः शिवसृष्टिकाले त्वं पोषणे शङ्कर शुक्लवर्णः सुष्टयत्यये त्वं भवतीह कृष्णः कालत्रये त्वं समतां प्रपन्नः विकारलेशत्वयि नो कदाचित् त्वं शून्यचेष्टो हरशून्यकर्मा महानपि त्वं शिवशून्यरूपः श्रीराजराजेश्वर विश्वनाथ त्वं ब्रह्मखं सर्वजनान्तरात्मा मायाविहीनः सिननामधारी सर्वैर्विहीनोऽपि च सर्वयुक्तः श्मशानवासिन् निजतारकाख्य मन्त्रेण पापौघजनं पुनासि देहावसाने भवता यथाहं श्रीराजराजेश्वर तारणीयः दृष्टा पुरारे जनकर्मणस्त्वं दृष्ट्वा च तं नाथ विधाय शुद्धं तेजस्वरूपं निजरूपमेव करोसि हे विश्वजनाघिवास श्रीराजराजेश्वर देहि बुद्धिं देहस्य सम्बोहि प्रकाशकस्त्वम् अन्तः शयानो भगवन् जनानां जानासि शम्भो सकलं चरित्रम् श्रीराजराजेश्वर विश्वनाथ पदाब्जयो मध्यगतो वसामि आराधयन् वामिह लोकनाथ देहि प्रभो मे द्विजवंशभक्तिं त्वदीय गेहे श्रुतयो द्विजाश्च सर्वे लभन्ते सततं च शान्तिं
सदानुकूला हि तथैव दृष्टिः देया त्वया मेऽपि च विश्वनाथ जीवामि हेनाथ तवार्थमेव म्रिये च हेनाथ तवार्थमेव पुनर्भविष्यामि तवार्थमेव प्रदेहि शम्भो वरमेतमेव अशेषशेषोऽपि च शेषशेष शेषाधिसायि प्रलये च शेषः श्रीराजराजेश्वर विश्वनाथ त्वं वर्णनातीतविचित्ररूपः देहावसाने मणिकर्णिकायाः तीरं त्वया नेयमिदं शरीरम् श्रीराजराजेश्वर मे गतिस्त्वं न रक्षकः कोऽपि परस्त्वदन्यः श्रीराजराजेश्वर विश्वनाथ समर्पयेऽहं भवदङ्घ्रिमूले शरीरमात्मानमशेषमेतत् सर्वं त्वदीयं शिव तोभ्यमेव शिवो गतिर्मेऽस्ति शिवो मतिर्मे शिवोऽस्ति चित्तं शिव एव वित्तम् शिवोऽस्ति बन्धुः शिवमेव मित्रम् शिवात् परं किञ्चिदहं न जाने शुभां मतिं मे प्रभवन् प्रदेहि हे राजराजेश्वर राजहंस राजाधिराजोऽपि च राजरूपः त्वमेव शम्भो सुमतिप्रदाता कष्टातिकष्टं हर मे पुरारे न गन्तुमिच्छाम्युदरं जनन्याः नायातुमिच्छामि पुनर्भवाब्धि त्वदीयरूपं मयि नित्यमस्तु अहोति पुण्यं स्तव राजराजम् श्रीराजराजेश्वर नामयुक्तम् शृण्वन्ति गायन्ति च ये मनुष्यास्ते यान्ति पूताः परमेश्वरस्त्वम् पुण्यप्रदं स्तोत्रमिदं प्रभाते सायं पठेद्वा दिवसस्य मध्ये यदा कदा वा शिवसन्निधाने स सर्वसिद्धिं लभते मनुष्यः श्रीराजराजेश्वर विश्वनाथ स्तोत्रं कृतं श्रीधरणीधरेण सिद्धोपसङ्गेन पुरारिपुर्या तत्प्रेरितेनात्ममनःसुखार्थं वित्तार्थी लभते वित्तं सुतार्थी लभते सुतं ज्ञानार्थी लभते ज्ञानं सुखार्थी लभते सुखम्